ईकारान्तः स्त्रीलिङ्गः श्री शब्दः। ईकारान्तः स्त्रीलिङ्गः श्री शब्दः। श्रीः श्रीः श्रियौ श्रियौ श्रियः। श्रियः। हे श्रीः हे श्रीः हे श्रियौ हे श्रियौ हे श्रियः। हे श्रियः। श्रियं श्रियं श्रियौ श्रियौ श्रियः। श्रियः। श्रिया श्रिया श्रीभ्यां श्रीभ्यां श्रीभिः। श्रीभिः श्रियै श्रियै श्रीभ्यां श्रीभ्यां श्रीभ्यः। श्रीभ्यः श्रियाः श्रियाः श्रीभ्यां श्रीभ्यां श्रीभ्यः। श्रीभ्यः श्रियाः श्रियाः श्रियोः श्रियोः श्रीणां श्रीणां श्री श्री श्रियोः श्रियोः श्रीषु श्रीषु श्रीः श्रियौ श्रियः। श्रीः श्रियौ श्रियः श्रीः श्रियौ श्रियः। हे श्रीः हे श्रियौ हे श्रियः। हे श्रीः हे श्रियौ हे श्रियः हे श्रीः हे श्रियौ हे श्रियः। श्रियं श्रियौ श्रियः। श्रियं श्रियौ श्रियः श्रियं श्रियौ श्रियः। श्रिया श्रीभ्यां श्रीभिः। श्रिया श्रीभ्यां श्रीभिः श्रिया श्रीभ्यां श्रीभिः। श्रियै श्रीभ्यां श्रीभ्यः। श्रियै श्रीभ्यां श्रीभ्यः श्रियै श्रीभ्यां श्रीभ्यः। श्रियाः श्रीभ्यां श्रीभ्यः। श्रियाः श्रीभ्यां श्रीभ्यः श्रियाः श्रीभ्यां श्रीभ्यः। श्रियाः श्रियोः श्रीणां श्रियाः श्रियोः श्रीणां श्रियाः श्रियोः श्रीणां। श्री श्रियोः श्रीषु श्री श्रियोः श्रीषु श्री श्रियोः श्रीषु। श्रीः श्रियौ श्रियः हे श्रीः हे श्रियौ हे श्रियः। श्रीः श्रियौ श्रियः हे श्रीः हे श्रियौ हे श्रियः। श्रीः श्रियौ श्रियः हे श्रीः हे श्रियौ हे श्रियः। श्रियं श्रियौ श्रियः श्रिया श्रीभ्यां श्रीभिः। श्रियं श्रियौ श्रियः श्रिया श्रीभ्यां श्रीभिः। श्रियं श्रियौ श्रियः श्रिया श्रीभ्यां श्रीभिः। श्रियै श्रीभ्यां श्रीभ्यः श्रियाः श्रीभ्यां श्रीभ्यः। श्रियै श्रीभ्यां श्रीभ्यः श्रियाः श्रीभ्यां श्रीभ्यः। श्रियै श्रीभ्यां श्रीभ्यः श्रियाः श्रीभ्यां श्रीभ्यः। श्रियाः श्रियोः श्रीणां श्री श्रियोः श्रीषु श्रियाः श्रियोः श्रीणां श्री श्रियोः श्रीषु श्रियाः श्रियोः श्रीणां श्री श्रियोः श्रीषु। श्रीः श्रियौ श्रियः हे श्रीः हे श्रियौ हे श्रियः। श्रियं श्रियौ श्रियः श्रीः श्रियौ श्रियः हे श्रीः हे श्रियौ हे श्रियः। श्रियं श्रियौ श्रियः श्रीः श्रियौ श्रियः हे श्रीः हे श्रियौ हे श्रियः। श्रियं श्रियौ श्रियः श्रिया श्रीभ्यां श्रीभिः श्रियै श्रीभ्यां श्रीभ्यः।
श्रियाः श्रीभ्यां श्रीभ्यः श्रिया श्रीभ्यां श्रीभिः श्रियै श्रीभ्यां श्रीभ्यः श्रियाः श्रीभ्यां श्रीभ्यः श्रिया श्रीभ्यां श्रीभिः श्रियै श्रीभ्यां श्रीभ्यः श्रियाः श्रीभ्यां श्रीभ्यः श्रियाः श्रियोः श्रीणां श्री श्रियोः श्रीषु श्रियाः श्रियोः श्रीणां श्री श्रियोः श्रीषु श्रियाः श्रियोः श्रीणां श्री श्रियोः श्रीषु ईकारान्तः स्त्रीलिङ्गः श्री शब्दः श्रीः श्रियौ श्रियः हे श्रीः हे श्रियौ हे श्रियः श्रियं श्रियौ श्रियः श्रिया श्रीभ्यां श्रीभिः श्रियै श्रीभ्यां श्रीभ्यः श्रियाः श्रीभ्यां श्रीभ्यः श्रियाः श्रियोः श्रीणां श्री श्रियोः श्रीषु